व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दर्घमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तृतीयपादस्य व्याख्यानं प्रचलति। अद्य तावत् दिक्शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यो दिग्देश कालेष्वस्तातिः दक्षिणोत्तराभ्यां मतसुच उपरि उपरिष्टात् पश्चात् एन वन्यतरस्या मधुरे पंचम्याः इति सूत्राणां व्याख्यानं भवति। तत्रादौ दिक्शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यो दिग्देशकालेष्वस्तातिः इति सूत्रविषये वयं विचारं कुर्मः। तत्र काशिकाकारः एतस्य सूत्रस्य व्याख्यानं कुर्वन् प्रतिपादयति यत् दिशां ये वाचकाः ते दिक्शब्दाः भवन्ति। दिशां ये वाचकाः अर्थात् दिगर्थं ये कथयन्ति ते दिक्शब्दाः भवन्ति। तेभ्यः यथा पूर्वादिशब्दाः तेभ्यः दिक्शब्देभ्यः दिग्देशकालेषु अर्थात् यदा दिशार्थे वर्तन्ते, देशार्थे वर्तन्ते, कालार्थे वर्तन्ते, तो दिग्देशकालेषु अर्थेषु वर्तमानेभ्यः तेभ्यः दिक्शब्देभ्यः सप्तमी पंचमी प्रथमान्तेभ्यः ते शब्दाः दिग्देशवाचिनः दिग्देशकालवाचिनः सप्तम्यन्ताः भवन्तु, सप्तम्यन्ताः भवन्तु, पंचम्यन्ताः भवन्तु, प्रथमान्तो भवन्तु। तेभ्यः अस्तातिः इति प्रत्ययः भवति कस्मिन् अर्थे? स्वार्थे। यथा संख्यमत्र नेष्यते एवं नास्ति यत् या दिग्वाची शब्दः स सप्तम्यन्तः भवतु, या देशवाची शब्दः सः पंचम्यन्तः भवतु, या कालवाची शब्दः सः प्रथमान्तः भवतु, एवं नास्ति। केऽपि दिग्वाचिनः सन्ति ते प्रथम सप्तम्यन्ताः वा सन्तु, पंचम्यन्ताः वा सन्तु, प्रथमान्ताः वा सन्तु, सर्वेभ्यः अत्र अयम् अस्ताति प्रत्ययः भवति इति तात्पर्यं वर्तते। यथा पुरस्तात् वसति, तो पुरस्मिन् वसति इति पूर्वस्तात् वसति, पूर्वात् पूर्वस्मात् पुरस्मात् वसति इति अत्र एवं पुरस्तात् वसति, एवं पुरस्तात् आगतः, पुरस्तात् रमणीयम्। तत्र पुरः इति वाचिकशब्दात् अत्र पुरः वसति इति विग्रहे अत्र सप्तम्यन्तात् पुरःशब्दात् अत्र स्ताति प्रत्यय कृते सति पुरस्तात् इति रूपम्। एवमेव पंचम्यन्तः यः पुरःशब्दः तस्मात् स्ताति प्रत्ययेन पुरस्तात् आगतः। एवं प्रथमान्तः पुरः वर्तते, यः पुरः रमणीयः, यः पुरः रमणीयम् इति विग्रहे अत्र पुरस्तात् रमणीयम्। एवं तत्र अधः शब्दः वर्तते, अधः वसति इति अधस्तात् वसति, अधः आगतः इधस्तात् आगतः, अधः रमणीयम् इति अधस्तरम्। अत्र पुरःशब्दः अधःशब्दः एते अव्ययशब्दाः भवन्ति, दिग्वाचिनः वर्तन्ते।
एवं अग्रे तावत् काशिकाकारः प्रतिपादयति दिक्शब्देभ्यः इति किम् ऐन्द्रियां दिशि वसति। अत्र ऐन्द्र शब्दः केवलं दिग्वाची एव नास्ति, अन्यस्य अर्थस्यापि वाचकः भवति इति कृत्वा ऐन्द्र शब्दात् अत्र अस्ताति प्रत्ययः न भवति। एवं पंचमी सप्तमी प्रथमाभ्यः इति कथनस्य पूर्वं ग्रामगात्र द्वितीयान्तं पदं पूर्व इति शब्दः वर्तते, तस्मादपि अस्ताति प्रत्ययः न भवति। एवं दिग्देश कालेषु अर्थेष्वेव विद्यमानेभ्यः सप्तम्यन्त पंचम्यन्त प्रथमान्तेभ्यः दिग्वाचिभ्यः शब्देभ्यः अत्र अस्ताति प्रत्ययः भवति। यथा पूर्वस्मिन् गुरौ वसति, अत्र गुरु अर्थे अत्र पूर्व शब्दः वर्तते, न तु दिग्देश कालेषु अर्थेषु वर्तते, अत्रापि न भवति। अत्र प्रश्नः भवति अस्तात् इत्यत्र इकारः कथं वर्तते, तस्य सर्वणत्वं न भवति, तस्य अनासिकत्वात् संज्ञा भवति, तस्य पुनः अत्र इकारः किमर्थः इति अत्र प्रश्नः भवति। तदा उच्यते इकारः तकार परित्राणार्थः। यदा अत्र इकारः अन्त्ये भवति तदा हलन्त्यमिति सूत्रेण स्तात् इत्यत्र तकारस्य इति संज्ञा न भवति इति कृत्वा तत्र इकारः अत्र अनुबन्धत्वेन योजितः वर्तते इति कथनस्य आशयः। अत्र तावत् एतद्विषये चिन्त्यते यत् भाष्यकारः इह कस्मान् न भवति पूर्वस्मिन् देशे वसति इति अत्र विग्रहः प्रश्नः भवति। भाष्यकारः इति प्रश्नं वदति। पूर्वस्मिन् देशे वसति इति पूर्वशब्दः अत्र दिग्वाची नास्ति। अतएव अत्र भाष्यकारः प्रतिपादयति नैष देशः देशविशेषणम् एतत्। अत्र पूर्व शब्दः अत्र देशवाची नास्ति, देशविशेषणवाची वर्तते, अतः दिग्वाची अत्र नास्ति इति कृत्वा अत्र न भवति इति समाधानम् उक्तम्। अत्र कैयटस्य चिन्तनम् अति शोभनं वर्तते, विचारयामस्तावत् वयं। दिशां शब्दः दिक्शब्दः ये रूढ्या दिशि दिशः वाचकाः पूर्वादयः ते गृह्यन्ते, न तु ऐन्द्रियादयः यौगिकाः तत्र दिशः उपलक्षणत्वेन उपादनात् इह प्राप्नोति पूर्वस्मिन् गुरौ वसति। अत्र देश संबन्धात् काल संबन्धात् वा पूर्व शब्दः गुरौ वर्तते, तदर्थं विशेषणोपादानं दिग्देश कालेषु अस्ताति। विभक्तीनाम् उपाधीनां च साम्येऽपि यथा संख्याभावः तदर्थं स्वरितत्वात् प्रतिज्ञानात्। तत्र यथा पूर्वादयः स्वभावात् दिशि वर्तन्ते तथा देशकालयोरपि वर्तन्ते। यथा काले वर्तमानाः दिशं नापेक्षन्ते तथा देशेऽपि दिगनपेक्षाः एवं रूपेण अत्र कैयटः व्याख्याति। अग्रे कैयटः कथयति ननु दिगवच्छिन्नत्वात् पूर्वे गुरवः पूर्वे ब्राह्मणः अत्र कथं न भवति। एवं दिगत्वावच्छिन्नत्वात् देशोऽपि पूर्वादिः तत् कथम् उच्यते दिगनपेक्षेत इति चेत् उच्यते देशावच्छिन्नः दिगेव पूर्वादिरिति विनिगमनाविरहात् सुष्ठुत्वं देशेऽपि दिगनपेक्षा। यद्यपि भिन्नार्थे वृत्तित्वात् भिन्ना एव पूर्वादयः दिग्देशकालेषु तथापि तत्त्वव्यपदेशनिबन्धन सादृश्याश्रयः दिक्शब्देभ्यः व्यपदेशः। तात्पर्यं वर्तते केवलं दिक् तत्त्वार्थात् देशकालादि वक्तव्यत्वेन तत्र सादृश्यात् तत्र वर्तते, किन्तु ते शब्दाः दिग्वाचिनः एव भयूः इति रूपेण अत्र तेषां तथा कथनं व्यवहारः वर्तते। कारणमस्ति अत्र कश्चन अर्थविशेषः अत्र न निर्दिष्टः इति कृत्वा तत्र अनिर्दिष्टार्थः प्रत्ययः स्वार्थे भवन्ति इति नियमात् अत्र अयं प्रत्ययः स्वार्थे भवति इति प्रवर्तते। एवं स्थिते अत्र चोदकः पृच्छति कस्मान् न भवति पूर्वस्मिन् देशे वसति इति पूर्वशब्दस्य दिक्शब्दत्वात् देशवृत्तित्वाच्च इति प्रश्नः जायते। अत्र यथा पूर्वमुक्तमासीत् भाष्यकारः तस्य समाधानं वदति।
नैष देशः देशविशेषणं वर्तते। अत्र पूर्वशब्दः यः वर्तते सः देशवाचित्वेन न अत्र प्रयुक्तः वर्तते, अपि तु देश इत्यस्य विशेषणं वर्तते। अतः देशविशेषणत्वात् देशवाचित्वाभावः इति कृत्वा अत्र पूर्वशब्दात् तत्र स्ताति प्रत्ययः न भवति इति तात्पर्यम्। अतएव अत्र कैयटोऽपि तथा एव समाधाति आचार्यः नैष देशात् देशविशेषणम् इति। अयमर्थः विशेषणविशेषयोः काणखञ्जवत् कामचारात् यदा पूर्वार्थः विशेषत्वेन प्रकम्पते तदा देशः विशेषणत्वेन तदा प्रत्ययो भवति। तात्पर्यं वर्तते विशेषण विशेषयोः काणखञ्जवत् कामचारात्, कामचारात् अर्थात् व्यवहारात् यदा पूर्वार्थः विशेष्यत्वेन प्रकम्पते, यदा आदिपूर्वादयः शब्दाः अत्र विशेष्यत्वेन प्रकम्पन्ते देशाविशेषणत्वेन तदा प्रत्ययः भवति। अत्र किमस्ति, अत्र पूर्वशब्दः अत्र विशेषणत्वेन प्रयुक्तः, देशशब्दः अत्र विशेष्यत्वेन प्रयुक्तः, तत्र न भवितुमर्हति। वृत्तौ विशेष्यं प्राधान्यात् विशेषणान्तर्भावयितुं शक्नोति। वृत्तौ अर्थात् समासादि वृत्तौ, प्राधान्यात् तत्र विशेषं यद् वर्तते तत् प्राधान्यात् विशेषणम् अन्तर्भावयति, तस्मिन् अर्थे तत्र प्रेरयति। तो सत्यपिचान्तर्भावे दिग्देशकालानाम् तत्र अविशेषणान्तर्भावात् विशेषाभिव्यक्ते देशादि शब्दप्रयोगोऽपि भवति। यथा परस्तात् दिश आगतः, देशकालात् वा परस्तात् दिशा आगतः, परस्तात् देशात् आगतः, परस्तात् कालात् आगतः। तो अत्र कथम अत्र भवति, सत्यपिचान्तर दिग्देश कालानाम् अविशेषणान्तर्भावात् विशेषाभिव्यक्ते देशादि शब्दः प्रयोगो वर्तते। तो यदा तु देशः विशेषत्वेन प्रकम्पते पूर्वार्थः विशेषणत्वेन वर्तते तदा प्रत्ययाभावार्थात् तत् प्रत्ययः न भवति। दिग्देशकालेषु इत्यनेन उपाधिभावः दिगादीनां समर्थितः न तु प्राधान्यम्। अर्थात् एते देशकालवाचिनः तत्र प्राधान्यत्वेन एतेषां प्रयोगः न भवति, उपाधित्वेन। अर्थात् तत्र एते विशेषणत्वेन प्रवर्तिताः स्युः तदैव कार्यं स्यात्, एतेषां प्राधान्यं न भवति। वृत्तौ एतेषाम् अप्रधानत्वे वर्तते, अतः प्रधानम् अन्तर्भावयितुं शक्नोति। अत्र यद् भाष्यकारः यत् समाधानम् अकथितवान् नैष देश इति, तो नैष पूर्वार्थः देशत्वेन विशेष्यते, अर्थात् पूर्वशब्दः देशत्वेन अत्र प्रयुक्तः न वर्तते इति तात्पर्यम्। यो हि देशेन विशेष्यमाणः देशः भवति ततः प्रत्ययः भवति, न तु विशेषणात्। अत्र विशेषणत्वेन अत्र प्रयुक्तः वर्तते इति कृत्वा अत्र तेन न भवति इति अनेन प्रतीयते इत्यर्थः। अत्र कैयटः किञ्चित् स्वकीयं मतं प्रस्तौति, किञ्च तत्मतं विचारयामः वयम्। अन्ये त्वाहुः इति पदेन अत्र किञ्चित् कथयति कैयटः। अवध्यपेक्षार्थाभिधायिन्यः पूर्वादिभ्यः प्रत्ययेन भवितव्यम्। अर्थात् यदा अवधिवाचित्वेन पूर्वादयः शब्दाः प्रयुज्यन्ते तदा तेषां विशेष्यत्वं भवति। यदा च विशेषत्वेन प्रयुज्यन्ते तदा एते विशेषणवाचिनः भवन्ति। अतः अवध्यपेक्षार्थाभिधायिन्यः पूर्वादिभ्यः एव प्रत्ययः भवन्ति इति तात्पर्यं वर्तते। यही तु पूर्वदेशः अवधिनिरपेक्षः एव अत्र पूर्वशब्दः प्रयुज्यते इति कृत्वा अस्मान् न भवति इति समाधानं प्रस्तौति कैयटः। तथा हि पूर्वदेशात् दक्षिणपदं गच्छन् कुत आगतः त्वम् इति पृष्टः, तत्र पूर्वदेशात् आगतोऽहम् इति प्रतिवक्ति। अत्र प्रत्यागच्छन् च दक्षिणपथात् इति, तत्र नैष देशः इत्यस्य अयम् अर्थः न अयम् अवधिमत्वेन देशः उपात्तः। अवधिमत्वेन अत्र देशः न उपात्तः इति कृत्वा अत्र न भवति। किं तर्हि अवधिनिरपेक्षदेशस्यैव तद्विशेषणं वर्तते। वास्तवी तु व्यवस्था विद्यते इति सर्वनाम संज्ञा प्रवर्तते इति तात्पर्यम्। इत्येव रूपेण एतस्य समाधानम् अत्र कैयटः विदधाति। तस्य तात्पर्यं सम्यक्तया वक्ति भाष्यकारस्य।
अत्र अन्ये तु इति विषये नागेशः अपि किञ्चित् वक्ति। किं कथयति नागेशः पश्यामः तावत्। अन्ये तु इति मतं तु अक्षरस्वारस्याननुगुणत्वात् अरुचिग्रस्तम् इति स्पष्टमेव। अर्थात अक्षर स्वारस्य अननुगुणत्वात् अक्षराण तत्र तात्पर्यं किं वर्तते एतस्य विषये तत्र तस्य अनुगुणत्वं नास्ति इति कृत्वा अन्ये तु इति मतं शोभनं नास्ति इति तात्पर्यं वदति। अत्र नागेशः सः कथयति एवं नास्ति यत् पूर्वशब्दः तेन रूपेण प्रयुक्तः किन्तु किमस्ति तर्हि अत्र नागेशः वदति किञ्च वास्तव्यव्यवस्थाम् आदाय उपात्त व्यवस्थापकपदकं सर्वनामत्वं भवति। यथा अत्र पूर्वं यत् सूत्रं वर्तते पूर्वपरावर्दक्षोत्तरापराधाराणि व्यवस्थायां संज्ञायां तत्र व्यवस्थार्थे एव पूर्वादयः शब्दः सर्वनामत्वेन अङ्गीकृताः। तदा यदा व्यवस्थात्वेन भवति तो स्वाविधेयापेक्षावधि नियमो व्यवस्था अनेनैव तत्र सिद्ध्यति। ततः पृथक्तया तस्य कथनस्य आवश्यकता नास्ति इति मत्वा अत्र नागेशः अत्र कथयति वास्तव्य व्यवस्थाम् आदाय उपात्त व्यवस्था पदकं सर्वनामत्वं भवति। अनुपात्य व्यवस्थापक पदकः प्रत्ययः न प्रवर्तते इत्यत्र मानाभावः। तत्र अनुपात्य व्यवस्थापक पदकः प्रत्ययः न भवति तत्र उपात्य व्यवस्थापक पदात् तत्र प्रत्ययः भवति इत्यत्र किमपि प्रमाणं नास्ति। अर्थात् यत्र कुत्रापि विशेषत्वेन प्रयुक्तः वर्तते शब्दः तत्र प्रत्ययः भवति इति तात्पर्यकं सुखीयं व्याख्यानं नागेशः वदति। अत्र एतद् विषये किं करणीयम्? सामान्य रूपेण विशेषत्वेन प्रयुक्तः यः शब्दः तस्य ग्रहणं करणीयं वा? आहुस्वित अत्र एतेषां शब्दानां यत्र व्यवस्थात्वेन प्रयुक्तता वर्तते तेषां ग्रहणं किमत्र उचितं वर्तते इति प्रश्नः भवति। यतोहि यत्र विचारद्वयं प्रयुक्तं वर्तते। अत्र मान्यता सामान्य रूपेण पूर्वादिशब्दाः दिग्वाचिनः ये प्रयुक्ताः भवन्ति ते सामान्येन व्यवस्थायां प्रयुक्ताः भवन्ति। यतु संज्ञात्वेन प्रयुक्ताः भवन्ति तो संज्ञात्वेन यदा प्रयुक्ताः भवन्ति तदापि तेषां या संज्ञा वर्तते तस्मिन् दिशि तत्र दिशि विशेषे तत्रापि तत्र व्यवस्थात्वं यथा अत्र यतोहि ते सापेक्ष शब्दाः अयं पूर्वः इत्युक्ते कस्मात् पूर्वः इत्युच्यते अतः अवध्यपेक्षा भवत्येव इति कृत्वा अत्र कैयटकथनं यद् वर्तते तत् असमीचीनं नास्ति इति वक्तुं शक्यते। अस्तु तावत् अग्रे सूत्रं वर्तते दक्षिणोत्तराभ्यां मतसुच। दक्षिणोत्तराभ्यां मतसुच इति विषये अत्र काशिकाकारः वदति दक्षिणशब्दात् उत्तरशब्दात् दिग्देशकालेषु तत्र एताभ्यां वर्तमानाभ्यां सप्तमी पंचमी प्रथमान्ताभ्यां स्वार्थे अतसुच प्रत्ययः भवति। अत्र यत् पूर्वं सूत्रं वर्तते दिग् शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यो दिग्देशकाले श्वस्तातिः इति तस्मात् सूत्रात् अत्र सप्तमी पंचमी प्रथमाभ्यो दिग्देशकालेषु इति सूत्रं
अत्र एवं रूपेण इति सूत्रस्य भागः अत्र अनुवर्तते। तेन दक्षिणोत्तराभ्यां दिशकालेषु वर्तमानाभ्यां सप्तमी पंचमी प्रथमान्ताभ्यां स्वार्थे अतसुच प्रत्ययः भवति इत्यर्थः सम्पद्यते एतस्य सूत्रस्य। अत्र अयम् अतसुच प्रत्ययः दक्षिणोत्तर विषये अत्र अपवादः वर्तते अस्ताते। तो दक्षिण शब्दात् उत्तर शब्दात् अत्र तत्र दिग्देशकालेषु अर्थेषु अत्र वर्तमानाभ्याम् अत्र एताभ्यां सप्तम्यन्ताभ्यां पंचन्ताभ्यां प्रथमान्ताभ्यां वा अत्र अतसुच प्रत्ययः भवति अस्ताति प्रत्ययम् अपवादत्वेन बाधयित्वा इति निष्पद्यते। अत्र काशिकाकारः वदति दक्षिणा शब्दः काले न संभवति, अतः दिग्देशवृत्तिः परिगृह्यते। दक्षिणतः वसति, दक्षिणतः आगतः, दक्षिणतः रमणीयम्। किन्तु उत्तर शब्दः उभयत्र वर्तते, उत्तरकाले इति प्रयोगः भवति। उत्तरकाल तत्र कालवाची अपि भवति, इसलिए अतः अत्र उत्तरतः वसति, उत्तरतः आगतः, उत्तरतः रमणीयम् इति सर्वं भवति। अत्र अकारः विशेषणार्थः षष्ठ्यतसर्थ प्रत्ययेन इति। अत्र दक्षिण शब्दात् उत्तर शब्दात् अतसुच इति प्रत्ययः कृतः वर्तते। तो तसुच इत्यपि प्रत्ययः स्यात्, तदापि दक्षिणतः उत्तरतः इति प्रयोगः स्यात्। किमर्थम् अत्र अकारः दत्तः वर्तते? तदा उच्यते अत्र अकारः विशेषणार्थः वर्तते। कुत्र विशेषणार्थः अत्र प्रयुक्तः वर्तते? तो षष्ठ्यतसर्थ प्रत्ययेन अत्र अतसर्थ इति विशेषणार्थम् अत्र प्रयुक्तः वर्तते। कृत्वा अयम् अकारः अत्र प्रत्यये उपात्तः वर्तते इति एवं रूपेण तस्य व्याख्यानं काशिकाकारः विदधाति। भाष्यकारः अपि अत्र चिन्तयति किमर्थम् अतसुच क्रियते न तु तसुच एव क्रियेत। पूर्वमेव अयं प्रश्नः अत्र उपात्तः वर्तते। अत्र अतसुच इति कथं क्रियते? अर्धमात्रा लाघवेन पुत्रो सम्मन्यन्ते वैयाकरणाः इति धिया अत्र कारस्य अनुच्चारणे तसुच इत्येव इत्युक्तेपि प्रत्यय तत्र यः प्रत्ययान्तः शब्दः सिद्ध्यति तत्र न कश्चन रूप विशेषः परिवर्तते, तदेव रूपं भवति। अतसुच प्रत्यय कृतेपि दक्षिणतः उत्तरतः इति रूपम्, तसुच प्रत्यय कृतेपि दक्षिणतः उत्तरतः इति रूपम्। अपि तु अतसुच इति प्रत्यय कृते सति तत्र प्रक्रियायां तत्र गौरवम् अपि भवति। तो प्रक्रिया गौरवम् अथ च तत्र उच्चारणकृत गौरवम् इति, अतः अत्र आकारः नोच्चारणीयः इति वक्तुं शक्यते इति धिया अत्र अयं प्रश्नः वर्तते किमर्थम् अतसुच क्रियते न तु तसुच एव क्रियेत। तत्रापि अयम् अर्थः स्वार्थः चकारः न कर्तव्यः, स्वरार्थः चकारः न कर्तव्यः, प्रत्यय स्वरेणैव सिद्धम्। अत्र केवलम् अतस्सु इति प्रत्ययः भवतु, उकारस्य अन्ते सति अत्र सकारस्य संरक्षणं भवति इति कृत्वा अत्र तसु इति प्रत्ययः भवति। यतो हि तस् इति प्रत्यय तस् इति प्रत्ययः भवति तर्हि अत्र अन्तोदात्तता स्वयमेव सिद्ध्येत्। चिता इति सूत्रेणापि अन्तोदात्तता भवति, तस्य प्रत्यय स्वरेण अत्र अन्तोदात्तता स्यात्। किमर्थम् अत्र चकारोऽपि कृतः वर्तते इति प्रश्नद्वयम्। अतसुच इत्यत्र अकारः कथम्, अथ च चकारः अनुबन्धः कथम् इति प्रश्नद्वयम्। उच्यते कारूपसिद्धि, यदा अत्र चकारः न क्रियते अकारोप न क्रियते तर्हि रूप सिद्धि कथं भूता स्यात्। तदा उच्यते कारूप सिद्धि दक्षिणतः ग्रामस्य उत्तरतः ग्रामस्य इत्येव तत्र प्रयोगः सिद्ध्येत।
दक्षिणोत्तर शब्दौ अकारान्तौ तसु शब्दः प्रत्ययः। दक्षिण शब्दः उत्तर शब्दः एतौ द्वौ अपि अकारान्तौ भवतः। यदा तस् इति भवति तर्हि वर्णसम्मेलने सकारश्रुत विसर्गे स्वाधिकार्यादि कृते कृते दक्षिणतः उत्तरतः इति सिद्ध्येत। भवेत् सिद्धं यदा अकारान्तौ, यदा एतौ अकारान्तौ तदा एतौ सिद्ध्यतः। यदा तु खलु आकारान्तौ तदा सिद्ध्यति। यदा आकारान्तौ एतौ भवतः तदा कथं सिद्धि स्यात्? तत्र तदा तु दक्षिणातः उत्तरातः इति रूप सिद्धि स्यात् तसु प्रत्यय कृते सति। तदा अत्र एतदर्थम् अत्र अतुस् क्रियते। यदा अतुस् क्रियते तत्र वसंज्ञायां जातायां दक्षिणाघटकस्य आकारस्य उत्तराघटकस्य आकारस्य लोपे वर्णसम्मेलने कृते से दक्षिणतः उत्तरतः इति सिद्ध्यति। उच्यते तदापि सिद्ध्यति। कथं? पुंगवद्भावेन। पुंगवद्भावः स्यात्। पुंगवद्भावेन सति तत्र ह्रस्वः स्यात्। कथं पुंगवद्भावः? केन सूत्रेण अर्थात् पुंगवद्भावो भवति? तो तस्लादेशो कृत्वा शुचः, तस्लादेशवा कृत्वा शुचः इति सूत्रेण अत्र पुंगवद्भावः भवेत्। तदा उच्यते न सिद्ध्यते। भाषित पुंस्कस्य पुंगवद्भावः भवति न च एतौ भाषित पुंस्कौ। अर्थात पूर्वं यदा सः शब्दः पुल्लिंगे प्रयुक्तः भवेत् अनन्तरं तत्र स्त्रीलिंगे प्रयुक्तः वर्तते तदा तत्र सः भाषित पुंस्कः भवति, तस्य पुंगवद्भावः भवति। न च एतौ भाषित पुंस्कौ भवतः इति कृत्वा अत्र न भवितुमर्हति। ननु च भो दक्षिण शब्दः उत्तर शब्दः च पुंसि भाष्येते। पुल्लिंगे दक्षिण शब्दः यथा दक्षिणः पन्थाः उत्तरः पन्थाः इति प्रयोगो भवति। तर्हि अत्र पुल्लिंगे वर्तते दक्षिण शब्दो उत्तर शब्दोऽपि। तेन अत्र पुंगवद्भावः भाषित पुंस्कत्वात् अत्र पुंगवद्भावः स्यात्। उच्यते समानायाम् आकृतौ यद् भाषित पुंस्कम् इत्युच्यते आकृत्यन्तरे चैतौ भाषित पुंस्कौ। यदा यद् भाषित पुंस्कम् समानायाम् आकृतौ यद् भाषित पुंस्कम् इत्युच्यते आकृत्यन्तरे चैतौ भाषित पुंस्कौ स्यात्। दक्षिणोत्तरे इति दिक् शब्दौ, दक्षिण उत्तर इति व्यवस्था शब्दौ। दक्षिणोत्तर इत्यत्र दक्षिण शब्द उत्तर शब्द अत्र दिक् शब्दौ वर्तेते। अत्र दक्षिण शब्द उत्तर शब्द व्यवस्था शब्द वर्तेते। अतः अत्र कथम अत्र भवितुमर्हति? अन्या दिगाकृति अन्या व्यवस्थाप्यकृति इति एवं कैयटः व्याख्याति। अर्थात व्यवस्था वाचकत्वं भिन्नम् अथ च दिग्वाचकत्वं भिन्नम्। अतः तत्र न भवितुमर्हति। दिशि वर्तमानः पूर्वादयोः निमित्तान्तरनिरपेक्षाः, निमित्तस्य तत्र अपेक्षां न कुर्वन्ति। दिग्देशकालयोस्तु व्यवस्थापेक्षा, दिग्देशकालेषु वर्तमानाः तत्र व्यवस्थापेक्षा भवन्ति इति अत्र एवं विचारः भवति एतस्य। अत्र व्यवस्थापेक्षा इत्यस्य किं तात्पर्यं वर्तते? तदा उच्यते अवधि सापेक्ष प्रवृत्ति निमित्ता इत्यस्य अर्थं भवति व्यवस्थापेक्षा इत्यस्य। तत्तत् अवधि कोदयाचल सन्निहित देशत्वादि समन्वितं पूर्वदेशत्वादि दिग् वाचकेषु शब्दः एव प्रवृत्ति निमित्तं वर्तते। तद्भावे एव वा न तस्य भाव इति सूत्रोक्तादि शब्देषु इव अन्यत्र अवधि साकांक्ष धर्मः इति एव रूपेण एतस्य तात्पर्यं नागेषु कथितवान्। अग्रे तावत् भाष्यकारः एतद् विषये चिन्तयति यदि पुनः दिक् शब्दाः अपि व्यवस्था शब्दाः स्युः कथं यानि दिगपदिष्टानि कार्याणि। यदि पुनः दिश दिग्वाचकाः शब्दाः अपि व्यवस्था शब्द अर्थात व्यवस्थावाचकाः स्युः कथं यानि दिगपदिष्टानि कार्याणि तानि स्युः। दिशाः यदा व्यवस्थां वक्षन्ति, यदा दिशाः व्यवस्थां वक्षन्ति तदा एते दिक्शब्दाः अपि तत्र व्यवस्था शब्दाः स्युः।
इति भाष्यकारः एतस्य तात्पर्यं वदति। अत्र कैयटस्य कथनम् अत्रापि तत्र ध्येयं वर्तते। कैयटः अत्र एतस्य व्याख्यानं सम्यक् विदधाति। सः कथयति सर्वत्र व्यवस्था शब्दाः सन्तु इति भावः। यदि पूर्वदिक् शब्दाः अपि व्यवस्था शब्दाः स्युः इत्यस्य तात्पर्यं भवति यत् सर्वत्र व्यवस्था शब्दाः सन्तु इत्यत्र, अर्थात् सर्वत्र नाम सर्वेषु दिग्वाचक शब्देषु व्यवस्था शब्दाः सन्ति इति भावः। अत्र व्यवस्था मर्यादा इति केचिदाहुः। अत्र व्यवस्था शब्दः मर्यादा वाचकः इति केषाञ्चित् कथनं वर्तते। एवं तु उत्तराः कुर्वः इति संज्ञायां मर्यादापेक्षणात् कुरूनुत्तरेण प्यासीनानाम् उत्तराः कुर्वः इति प्रयोगात् व्यवस्था भावात् असंज्ञायाम् इति प्रतिषेधानर्थक्य प्रसंगात् यावद् द्रव्यमनापायो व्यवस्था इत्यपरे मन्यन्ते। यावद् द्रव्य अनपायः व्यवस्था, अर्थात यत्र द्रव्यस्य अनपायः असंबन्धः भवति। एवं रूपेण दक्षिणाघातका सत्सेव गायकेषु प्रावीण्य लक्षणस्य दाक्षिण्यस्य कदाचित् कत्वात् व्यवस्था भावः, अर्थात व्यवस्थस्य अभावः वर्तते। एवं दिग्देश काल संज्ञासु व्यवस्था सद्भावः। मर्यादा लक्षण व्यवस्थावादिनः उत्तरः कुर्वः इत्यत्रापि मेरुं जम्बूद्वीपं वा अपेक्ष उत्तरत्व विज्ञानात् प्रयोग काले निरूढत्वात् व्यवहारस्य प्रयोक्तिभिः अनपेक्षमाणापि वस्तुतः व्यवस्था अस्ति इति मन्यन्ते। एवं रूपेण अत्र दिग्वाचिनः अपि शब्दाः व्यवस्थावाचिनः भवन्ति इति तात्पर्यं वदति नागेशः। अन्ये तु परस्परापेक्षात्म स्थितिः इति व्यवस्था इत्येवं कथयन्ति। अत्र भाष्यकारस्य यत् कथनं वर्तते कथं यानि दिगवदिष्टानि कार्याणि इति विषये अत्र कैयटः वदति दिक्शब्देभ्यः सप्तमी इत्यादि विहितानि व्यवस्था शब्दत्वे हि दिशा उपलक्षणत्वं न स्यात्। दिशा उपलक्षणत्वं भवतु वर्हति तस्य अनिमित्तत्वाभावात्। अग्रे तावत् यत् दिशो यदा व्यवस्था वक्ष्यन्ति इति विषये अत्रापि कैयटः कथयति निमित्तवतोपि अर्थस्य उपलक्षणत्वात् तथा संख्या शब्दाः कालवृत्तयः कालशब्दत्वात् कालाधिकरण विहित तत्प्रत्ययभाजः षष्टिका वर्षाणि भूता साष्टिका। एवं रूपेण अत्र प्रयोगः भवति। अग्रे तावत् भाष्यकारस्य चिन्तनं वर्तते यदि तर्हि यो यो दिशि वर्तते स स दिशि शब्दः रमणीयादिषु अतिप्रसंगः भवति रमणीयादिक् शोभनादिक्। यदा एवं उच्यते दिशा विषये ये शब्दाः प्रवर्तन्ते तेषां तथा प्रयोगः भवति। यदि तर्हि यो यो दिशि वर्तते, यो दिशि वर्तते अर्थात् दिशि विषये दिग् विषये तस्य व्यवहारिक प्रयोगः भवति स स दिक् शब्दः भवति। एवं रमणीयादिषु अतिप्रसंगः भवति। अनया रीत्या किं स्यात् रमणीयादिषु अतिप्रसंगाति व्याप्तिः स्यात् रमणीयादिक शोभनादिक इत्यपि स्यात्। अत्र सर्वेषु विषये अत्र एवं भूतः प्रयोगः भवति। अत्र कैयटः कथयति रमणीयादयः गुणक्रियानिमित्ताः दिशि वर्तमानाः दिक्शब्देन व्यपदिश्येरन् इति तात्पर्यं वर्तते। अथमतमेतत् दिशि दृष्टः दिग्दृष्टः दिग्दृष्टः शब्दः दिक्शब्दः एवं समासः दिक्शब्दः इत्यस्य क्रियते। दिशि दृष्टः यः शब्दः स दिक्शब्दः मध्यमपदरूपी समासः इति दिशं यो न व्यभिचरन्ति। दिशं यो न व्यभिचरन्ति इत्यत्र अर्थात् दिशं विहाय कमपि अन्यम् अर्थं न कथयन्ति।
न रमणीयादिषु अतिप्रसंग होती अनया रमणादिषु अतिप्रसंगा न भवति तो रमणीयादि शब्दाः दिशि न दृष्टाः सन्ति पुंवद्भावस्तु न प्राप्नोति पुंवद्भाव विषये यः प्रसंगः कृतः सो तत्तु सः तु न प्राप्नोति कथम् एवं तर्हि सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः वक्तव्यः दक्षिणोत्तरा पूर्वाणाम् इत्येतयोरर्थम् तो एवं अत्र समाधानं जातम् यत्र पुंवद्भावस्य प्रतिवृत्तिः भवति एवं तर्हि सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इति कथनीयः तेन दक्षिणोत्तर पूर्वाणाम् इत्येवमर्थम् अत्र उच्यते तेन अत्र कश्चन दोषः न भवति अग्रे तावत् अत्र विचारः प्रवर्तते विशेषणार्थं तर्हि विशेषणार्थं स्यात् को विशेषणार्थः षष्ठ्यतसर्थ प्रत्ययन इति षष्ठ्यतसर्थ प्रत्ययन इत्युच्यमाने इहापि स्यात् ततो ग्रामात् यतो ग्रामात् अत्र विशेषणार्थत्वेनैव तस्य प्रयोगः भवति एवं समाधानम् अत्र उक्तवान् भाष्यकारः तत्समर्थनम् अत्र कैयटोपि कृतवान् तथा व्याख्यानेन अग्रे तावत् भाष्यग्रन्थः वर्तते तत्र सूत्रं वर्तते उपरि उपरिष्टात् इस सूत्रस्य व्याख्यानं करोति तावत् काशिकाकारः उपरि उपरिष्टात् इत्येतौ शब्दौ निपात्येते कस्मिन् अर्थे अस्माकं अर्थे आदि देशकालेषु वर्तमानेषु एतेषु तत्र भवति ऊर्ध्वस्य उपरि भावः लिल रिष्टात् तिल इति च प्रत्ययो निपात्येते अत्र ऊर्ध्वम् ऊर्ध्वे इति ऊर्ध्वे वसति ऊर्ध्वे वसति इति उपरि वसति उपरिष्टात् वसति एवमेव तत्र अन्येषु अर्थेषु एतस्य प्रयोगः भवति तो अत्र ऊर्ध्वम् ऊर्ध्वे वसति इति विग्रहे अत्र ऊर्ध्व शब्दात् तत्र यदा रिल प्रत्ययः तदा अत्र ऊर्ध्व इत्यस्थाने उप इति भावः रिल प्रत्यय एवं अत्र प्रयोगः उपर इति जायते एवमेव इष्टात् तत्र इष्टातिर् इति प्रत्ययः अत्रापि ऊर्ध्व इत्यस्थाने उपर इति आदेशः तेन उपरिष्टात् इति रूपं भवति अग्रे तावत् अत्र भाष्यकारस्य चिन्तनं किमस्ति एतत् चिन्तनं तु न तत्र काशिकाकारस्य आसीत् भाष्यकारः कथयति उपरि उपरिष्टादिति किं निपात्यते ऊर्ध्वस्य उपभावः रिष्ट रिष्टातिलौ च प्रत्ययो ऊर्ध्व शब्दस्य उपभाव अर्थात् उप इति आदेशः भवति रिल इति प्रत्ययः रिष्टातिल इति प्रत्ययः अतः एतौ प्रत्ययो यदा भवतः तदा उपरि इति उपरिष्टात् इति च इति रूपद्वयं सिद्ध्यति इत्थम् अत्र भगवान् भाष्यकारः एतस्य व्याख्यानं कृतवान् अग्रे तावत् सूत्रं वर्तते पश्चात् इति तो पश्चात् इति सूत्र विषये काशिकाकारः कथयति पश्चात् इत्ययं शब्दः निपात्यते अस्ताते अर्थे अस्ताते अर्थे अयमपि शब्दः निपात्यते कथं भवति तदा अपरस्मिन् भावः क्षमतां तो अपरस्मिन् वसति अपरस्मात् आगतः अपरः रमणीयः एवं रूपेण अत्र विग्रहे अत्र पश्चात् इति सूत्रेण किं भवति यद्यपि सर्वनिपातनात् भवति कस्मिन् अर्थे भवति सातेरर्थे भवति किन्तु कार्यं किं भवति अपरस्य स्थाने पश्च इति आदेशः पूर्वं पश्च इति आदेशः भवति अनन्तरं किं क्रियते तो अत्र
एतस्मिन् विषये अपरस्य पश्चभावः आतिः इति प्रत्ययश्च भवति निपातनात्। तो अपरस्यां दिशि वसति इति विग्रहे अत्र अपर शब्दस्य स्थाने पश्च इति आदेशः आतिश्च प्रत्ययः एतस्य तत्तादृशं स्वरूपं सिद्ध्यति। एवमेव अपरस्यां दिशि वर्तते पश्चात् दिशि वर्तते, अपरस्मात् दिशः आगता है पश्चात् दिशः आगता है। एवमेव अत्र अग्रे तावत् अपरः रमणीयः या अपरं रमणीयम् इति पश्चात् रमणीयम् एवं रूपेण अत्र प्रयोगः भवति। दिक्पूर्वपदस्यापरस्य पश्चभावः वक्तव्यः आतिश्च प्रत्ययः दक्षिण पश्चात् उत्तर पश्चात्। अत्र वार्तिककारः वार्तिकम् अत्र प्रयुनक्ति यत् दिक्पूर्वपदः यत् पूर्वपदं यत् वर्तते तस्य तथाभूतस्य अपरस्य पदस्य स्थाने पश्च इति आदेशः भवति, आति इति प्रत्ययश्च भवति। तेन पश्च आति सवर्ण दीर्घे अथ च आति घटकस्य इकारस्य इति संज्ञालोपे चतुर्थे सति पश्चात् इति रूपं सिद्ध्यते। एवं दक्षिण पश्चात् उत्तर पश्चात् इत्यपि रूपं जायते। अर्धोत्तर पदस्य दिक्पूर्व पदस्य पश्चभावः वक्तव्यः। एवं अर्धोत्तर पदस्य अर्थात अर्ध शब्दस्य उत्तर पदस्य एवं दिक्पूर्व पदस्य अर्थात अर्ध उत्तर पदं भवेत्। दिग्वाची यः शब्दः पूर्वादि शब्दः सः तत्र उत्तर पदत्वेन स्यात्, तदा अत्र पश्चभावो भवति। यथा अत्र दक्षिण पश्चार्धः, तो दक्षिणार्धः इति विषये अत्र दक्षिण पश्चार्धः इति भवति अर्धोत्तर पदे। एवमपि अत्रापि तथैव भवति। अत्र उत्तर पश्चार्धः दक्षिण पश्चार्धः उत्तर पश्चार्धः इत्यपि रूपं तथैव वर्तते। विना पूर्वपदेन पश्चभावो वक्तव्यः अत्र पश्चार्धः इति भवति। तो एवं एतस्य प्रयोगस्य सिद्धिः एतस्य सूत्रस्य विचारः अत्र काशिकाकारेण विहितः वर्तते। भाष्यकारः अत्र तथैव चिन्तयति। पश्चादिति किं निपातते, अपरस्य पश्चभावः आतिश्च प्रत्ययः अपरस्य पश्चभावः निपातनात् भवति, आति इति प्रत्ययो तेन पश्चात् इति रूपं सिद्ध्यते। दिक्पूर्वपदस्य दिक्पूर्वपदस्य च अपरस्य पश्चभावः वक्तव्यः। यदा दिग्वाची शब्दः पूर्वपदे भवति अपर शब्दः उत्तरपदत्वेन वर्तते तदापि तत्र अपर शब्दस्य स्थाने पश्चभावः भवति, आति इति प्रत्ययः भवति। तेन दक्षिण पश्चात् उत्तर पश्चात् इति रूपं जायते। एवं अर्धोत्तर पदस्य च समासे समास व्यवस्थायां यदा अर्धोत्तर पदं स्यात् तदापि अपरस्य अत्र पश्चभावः भवति। यह तत्र दक्षिणापरार्धः उत्तरापरार्धः इति शब्दः वर्तते। अत्र दक्षिण शब्दात् अत्र अपर शब्दः उत्तरपदात् तत्र अपर शब्दः उत्तरपदत्वेन अर्ध शब्दः वर्तते। तर्हि अस्याम् अवस्थायाम् अत्र किं भवति, अपर शब्दस्य स्थाने पश्च इति आदेशः क्रियते। तदा तस्मिन् समये अत्र यद् रूपं निष्पद्यते तच्च किं दक्षिण पश्चार्धः उत्तर पश्चार्धः इति। अर्धे च परतः अपरस्य पश्चभावः भवति पश्चार्धः इति। एवं एतस्य सूत्रस्य व्याख्यानम् अत्र भगवता भाष्यकारेण कृतम्। अग्रे तावत् सूत्रं वर्तते एन वन्यतरस्या मधुरे पंचम्याः। काशिकाकारः एतस्य सूत्रस्य व्याख्यानं कुर्वन् कथयति यत् उत्तर अधर दक्षिण शब्देभ्यः उत्तर शब्दात् अधर शब्दात् दक्षिण शब्दात् एन प्रत्ययः भवति। एन इति प्रत्ययः विधीयते।
भवति अन्यतरस्याम अस्तातेरर्थे। अन्यतरस्याम, तो अन्यतरस्याम अर्थात विकल्पेन। तत्र तत्र किं भवति? तत्र उत्तराधर दक्षिण शब्देभ्यः अनः प्रत्ययः भवति विकल्पेन अस्तातेः अर्थे। अदूरे चेद अवधिमानधेर् भवति। अदूरे अर्थात समीपे, चेत अवधिमानवधेः भवति, अवधिमान अवधि भवति यदा तदा। तो विभक्तित्रये प्रकृते पंचम्यः इति पंचमी पर्युदश्यते। अत्र विभक्तित्रय नाम सप्तमी पंचमी प्रथमा। एतत् कस्मिन् अर्थे? अदूरे चेद अवधि मानयोः। तो एतासाम् अवस्थायाम् अत्र किं क्रियते? विभक्तित्रये प्रकृते पंचम्याः इति पंचमी पर्युदश्यते, अर्थात पंचमी विषये न भवति। तेन अयं षष्ठी प्रथमान्त विषये प्रवर्तते, प्रथमान्ते प्रवर्तते। एवमेव सप्तम्यन्तादपि प्रवर्तते प्रत्ययः। उत्तरेण वसति, उत्तरात् वसति, उत्तरतः वसति इति रूपं भवति अत्र येन प्रत्ययगते सति। तो एवं अग्रे उच्यते अत्र उत्तरेण रमणीयम्, उत्तराद् रमणीयम्, उत्तरतः रमणीयम्, अधरेण रमणीयम्, अधरात् वसति, अधस्तात् वसति। अत्र स्ताति प्रत्ययो भवति, एन प्रत्ययो भवति। एवं अधरेण रमणीयम्, अधराद् रमणीयम्, अधस्ताद् रमणीयम्। एवं तत्र भवति दक्षिणे वसति, दक्षिणात् वसति, दक्षिणतः वसति, दक्षिणेन रमणीयं, दक्षिणाद् रमणीयं, दक्षिणतः भवति। अत्र अस्ताति प्रत्ययोऽपि भवति, एन प्रत्ययोऽपि भवति, तस् प्रत्ययोऽपि भवति, एवं तसिल् प्रत्ययः भवति। अत्र अदूरे इति किम्? उत्तरात् वसति। अत्र अदूरे समीपे, उत्तरात् वसति दीर्घकालिकं स्वरूपं यद् वर्तते। एवं एतस्य व्याख्यानम् अत्र कृतं वर्तते। अदूरे इति कथम् उक्तं वर्तते? यतोहि सूत्रे यत् लिखितमस्ति यत् एन वन्यतरस्याम् अदूरे अपञ्चम्यः इति कथितमस्ति। तर्हि अदूरे इत्यस्य किं तात्पर्यं वर्तते? तदा उच्यते उत्तरात् वसति अपञ्चम्य इति वक्तव्यम्। उत्तरात् आगतः तत् यत् स्वरूपम् एतस्य अस्ति तद्रीत्या अत्र तत्र अदूरे इति किम्? उत्तरात् वसति, तस् अदूरे अर्थात् दूरार्थे अत्र वर्तते कृत्वा अत्र प्रवर्तते। एवम् अपञ्चम इति उत्तरात् आगतः, अत्र उत्तरात् इति पञ्चम्यन्तं पदम्, अतः अत्र न भवति। अपञ्चम इति प्रागसेः, अपञ्चम्यः इति प्रागसे अर्थात् असि प्रत्ययस्तु पञ्चम्यन्ताद् अपि भवति। तत्र अतः पञ्चम्यन्तादपि असि प्रत्ययस्य विधानं भवति। केचित् इह उत्तरादिग्रहणं नानुवर्तयन्ति, अत्र उत्तरादिपद इत्यस्य ग्रहणं न कुर्वन्ति। एवम् अग्रे तावत् दिक्शब्दमात्रात्, तो एवम् अत्र दिक्शब्दमात्रात् अत्र प्रत्यय मन्यते तदा पूर्वेण भागम् अपरेण ग्राम एवं तत्र अर्थः तस्य निष्पद्यते। तो इत्थम् एतः सूत्रस्य व्याख्यानम् अग्रेपि कथयति। अदूर इति न स्मर्यते, अपञ्चमः इति वर्तते। दक्षिणा शब्दात् अच् प्रत्ययः भवति, अस्ति शब्दात् तत्र एवं तत्र दक्षिण शब्दात् उत्तर शब्दात् तत्र दक्षिण शब्दात् तत्र आच् प्रत्ययः भवति अस्तार्थे। तेन दक्षिणा वसति, दक्षिणा रमणीयम्। अपञ्चम्या इत्येव अयमपि प्रत्ययः तेन दक्षिणतः आगतः अत्र तसिल् प्रत्ययः भवति। एवम् अयं प्रत्ययः न प्रवर्तते। चकारः विशेषणार्थः, अञ्चोत्तरपदाजाः युक्ते एवं रूपे विशेषणार्थः अत्र चकारः वर्तते। अत्र आच् इति प्रत्यये एवं रूपेण तापि एतस्य व्याख्यानं सञ्जातम्। अग्रे वयं पश्यामः तावत्
अत्र भाष्ये एनवनतरस्य मधुरे पंचम्या इति विषये अपंचम इति प्रागसः अर्थात अपंचम्या इत्यस्य यत् अनुवर्तनं वर्तते तत्र अत्र आस् प्रत्यय इत्यस्मात् प्राक् एतस्य अधिकारः भवति। अपंचम इति लिख्यते प्राग् अस्प्रागसस्तत्र द्रष्टव्यम्। अत्र अग्रे यद्वर्तते द्वेष्यं विजानीयात् अविशेषेण तव उत्तरपञ्चम्यः इति उत्तरपञ्चम्यः अत्र विशेषं विजानीयात् इति उत्तरपञ्चम्यः इति तदाचार्यः सुहृद्भूत्वा अन्वाचष्टे अपञ्चम्या इति प्रागसः अर्थात् तस्य सर्वस्य विशेषणार्थं तथा प्रश्नः वर्तते। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।